ह्रीं क्लीं चामुण्डे स्वाहा। ॐ ऐं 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 ह्रीं क्लीं चामुण्डे स्वाहा। हरि ओम्। श्री गणेशाय नमः। अथ पुस्तके सरस्वती पूजनम्। ॐ नमः सिंहारूढे सिंहारूढे आगच्छदम् आगच्छद आगच्छ इमं पूजां गृहाणं गृह्णां स्वाहा। ॐ श्री सरस ॐ श्रीं ह्रीं सप्तसती सरस्वत्यै नमः। ॐ आवाहयामि। ॐ तव ॐ श्रीं चण्डिकाय नमः इति मन्त्रेण हं षोडशोपचारे पूजयतीति। ॐ अथ सर्वोऽहं दारमन्त्रम्। ॐ ॐ ह्रीं क्लीं श्रीं क्लीं श्रीचामुण्डदेवी ॐ शापाः अनुग्रह कुरु कुरु स्वाहा। ॐ 12 जपेत। ॐ हं ततः उत किल मन्त्रस्य ॐ हं श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत उत किल उत किल ॐ कुरु कुरु स्वाहा जपेति। ॐ अथ ॐ अथ कवच श्रीगणेशाय नमः। ॐ सरस्वत्यै नमः। ॐ कुसुमे श्रीगुरुभ्यो नमः। ॐ श्रीकुलदेवताभ्यो नमः। ॐ नाभि नमस्तु। ॐ ॐ नारायण नमः। ॐ नारायण नरोक्तमाय नमः। ॐ सरस्वत्यै दिव्यै नमः। ॐ दिव्यदवासाय नमः। नमः चण्डिकाय। ॐ मार्कण्डेयवाचमेद्गुयमित्यं ॐ षड् पञ्चाशतं ॐ ॐ सरोतः गं भवजं परितं जयन्ती ॐ पञ्चविंशां सति परितं विशुद्धदित्यां चतुर्दशः लोकात्मनं किलकं पठितम् अस्य श्रीचण्डिका कवचस्य परमाऋषि अनुपछन्द चामुण्ड देवता ऋषिमासुमाक्तं बीजं दिग्बन्धां देवतास्तहं श्रीजगतां कृत्यार्थ कवचं वाति विनियोग। ॐ नमः चण्डिकाय मार्कण्डेय मेद्वय परं सर्वलोकहं सर्वरक्षापरं तस्मै नैरतः परमः लोके सर्व रक्षाकरं हरिणां नयन कस्यचिदाख्यातं तन्मे ब्रूहि पितामह परमवाचनं अस्ति गुह्यतं विप्र सर्वभूतप्रकारकं देवश्लोकं कवचं पुण्यं तत् शृणोषु महामुनिः परं शैलपुत्री दीप्तिः ब्रह्मचारिणीति चन्द्रकण्ठेति कुष्माण्डेति चतुर्थमं पञ्चम स्कन्दमादिति षड् कात्यायनी च सप्तम कालरात्रि च महागौरीति चाष्टमं शिवदात्रिः च नवदुर्गः वैते वर्गीतः उतन्यः आत्मनवनीतः दयमानस्तु शत्रु मध्ये मे दुर्गमे एउटा यहाँ छ, एउटा चाहिँ अन्त मिसाउने भने चाहिँ बोलाएन त्यो पठाइदिउँ क्या। हुन्छ। सिद्धिप्रदायते त्वं स्मरन्ति देवेशि रक्षितुं तान् संशय प्रेतसमस्तः दोः चामुण्डबाराहि महिषां सनायन्द्रिः गजासमारूढा वैष्णवी गरुडासनं महेश्वरविघ्नरुडकुमारी शिखिबाणलक्ष्मीः पद्मासनदेवी पद्मास्तारिप्रियः वेदस्वरूः धरः देवी ईश्वरी बिर्खवाहनं ब्रह्मह्यं स्वाहं रुड सर्वः प्रणवगीतः नैद्यमातरः सर्वः सर्वयोगसमन्वितं नानावर्णो वादयः नानारत्नः पशुं विदः रस यन्त्ररथमारूढा देव्यः कोदसमः कुलः शङ्खचक्रगदाशक्तिहरं च मुसलायुधं खेटकं तमरं चैव परशुं वासमिव च कुन्तः युधं त्रिभिः शूरं साङ्गमायुधं दैत्यनं देवानां नाशय भक्तनमहं नम भयायः च हं धायन्य युधानिथहं धियं देवानां च नैतया वै नमः श्रीवस्तुः महारौद्रिः महागुरं गुरपराक्रमी महा बलिमोऽस्वै महां महामया विनाशिनीं त्राहि मां देवी तुष्टं तुष्टपक्षय शत्रूणां भयवर्धिनीः ॐ प्राच्यं रसतु मन्त्रिः अग्न्यायमग्निदेवतः ॐ दक्षिणाः नरतु वारहिणीत्या अङ्गधारिणीं परिचिरचितं वायव्यं मृगवाहिनीं उदीच्यं रक्ष्यं कविरैषां ऐशान्यहं शूलधारिणीं उदवामहं उदः परमाणिं रक्षित तथा वैष्णवी तथा एवं दशदिशो रक्ष चामुण्डां वाहनं जयाचितः वातु विजय वातु।